प्रधानमंत्री नरेन्द्र मोदी न्यूयॉर्क नगरं प्राप्तवान् न्यूयॉर्क नगरे अद्य प्रधानमंत्री संयुक्त राष्ट्रस्य 670तमं सत्रं संबोधयिष्यति प्रधानमंत्री नरेन्द्र मोदी वाशिंगटन नगरे क्वाड देशानां प्रमुखाणां शिखर सम्मेलनम् ऐतिहासिकं कथितवान् एषः सहयोगः विश्वशान्तये समृद्धये च कार्यं करिष्यति इत्यपि कथितम् सम्मेलने अमेरिकीय राष्ट्रपतिः जो बाइडेनः ऑस्ट्रेलिया देशस्य प्रधानमंत्री स्कॉट मॉरिसनः जापान देशस्य प्रधानमंत्री सुगा एते अपि संबोधितवन्तः क्वाड शिखर सम्मेलने सदस्य देशानां प्रमुखैः मुक्त हिंद प्रशांत क्षेत्रस्य समर्थनं कृतम् सम्मेलने हिंद प्रशांतः कोविड 19 रक्षा क्षेत्रे सहयोगम् इत्येते विषयाः अपि क्षेत्रीय वैश्विक प्रकरणानि च विशदेन चर्चिताः विदेश सचिवेन कथितम् अफगानिस्ताने आतंकवाद प्रसारणे अप्रत्यक्षतः पाकिस्तानस्य मुख्या भूमिका प्रधानमंत्री नरेन्द्र मोदी अमेरिका राष्ट्रपति जो बाइडेनेन सह द्विपक्षीय मेलनं कृतवान् प्रधानमंत्री उक्तवान् यत् द्वयोः देशयोः संबंध दृष्ट्या एतत् दशकं महत्वपूर्णम् द्वयोः देशयोः मध्ये महत्वपूर्ण अध्यायस्य प्रारम्भः प्रधानमंत्री नरेन्द्र मोदी अद्य ग्लोबल सिटीजन लाइव इति कार्यक्रमं आभासीय माध्यमेन संबोधयिष्यति एषः चतुर्विंशति होराणां कार्यक्रमः यस्य सजीव कार्यक्रमाणां प्रदर्शनं मुंबई न्यूयॉर्क पेरिस रियो डी जेनेरो सिडनी लॉस एंजेलिस लागोस सियोल नगरे च भविष्यति प्रधानमंत्री सौभाग्य योजनायाः चतुर्वर्षाणि सम्पूर्णानि देशस्य प्रत्येकं गृहे प्रकाशः भवेत् एतदर्थं 17-2000तमे वर्षे सितंबर मासस्य 25तिथौ पंडित दीनदयाल उपाध्यायस्य जयन्त्यावसरे सौभाग्य योजना प्रारब्धा आसीत् अस्याः योजनायाः अन्तर्गते निर्धन परिवारेभ्यः निःशुल्का विद्युतापूर्तिः प्रदत्ता अभिवादये अहमस्मि नीतीश भारद्वाजः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे अथ वार्ताः प्रधानमंत्री नरेन्द्र मोदी वाशिंगटन डीसी तः न्यूयॉर्क नगरं प्राप्तवान् यत्र सः संयुक्त राष्ट्र महासभायाः 670तमं वार्षिक सत्रं संबोधयिष्यति प्रधानमंत्री नरेन्द्र मोदी न्यूयॉर्क नगरे सत्र समये आद्य वक्ता रूपेण महासभां संबोधयिष्यति प्रधानमन्त्रिणा नरेन्द्र मोदिनः सह अमेरिकीय राष्ट्रपतेः द्विपक्षीय उपवेशनं जातम् प्रधानमन्त्री उक्तवान् यत् भारत अमेरिकयोः मध्ये दृढमित्रतायाः बीजारोपणं जातम् प्रधानमन्त्री एतान् सम्बन्धान् सम्पूर्ण विश्वस्य लोकतान्त्रिक देशानां कृते परिवर्तनकारी प्रतिपादितवान् अमेरिकीय राष्ट्रपतिना जो बाइडेनेन सह द्विपक्षीय वार्तानन्तरं प्रधानमंत्री नरेन्द्र मोदी स्वीय ट्वीट संदेशे उक्तवान् यत् अमेरिकीय राष्ट्रपतिना जो बाइडेनेन सह उत्तमं मेलनं जातम् महत्वपूर्ण वैश्विक प्रकरणेषु तस्य नेतृत्वं प्रशंसनीयम् वयं चर्चां कृतवन्तः यत् कथं भारतं अमेरिका च विविध क्षेत्रेषु सहयोगं अग्रे वर्धयिष्यतः अपि च कोविड 19 जलवायुः परिवर्तन सदृशानां प्रमुख आपत्तीनां निराकरणाय मिलित्वा कार्यं करिष्यतः प्रधानमन्त्रिणा नरेन्द्र मोदिना सह द्विपक्षीयोपवेशनानन्तरं राष्ट्रपतिः बाइडेनः ट्वीट माध्यमेन कथितवान् यत् अद्य प्रातः यदा वयम् अमेरिका भारतयोः सम्बन्धेतिहासे एकस्य नूतनाध्यायस्य प्रारम्भं कुर्वन्तः स्मः तदा अहं व्हाइट हाउस इति स्थाने प्रधानमन्त्रिणः नरेन्द्र मोदिनः आतिथ्यं कृतवान् अस्माकं देशः
विश्वस्य सर्वाधिकं बृहत् लोकतांत्रिक देशाः सन्ति अपि च वयं सर्वाधिक कठिन परिस्थितीनां सम्मुखीकरणाय प्रतिबद्धाः स्मः साकमेव प्रधानमंत्री नरेन्द्र मोदी अद्य ग्लोबल सिटीजन लाइव इति कार्यक्रमं आभासीय माध्यमेन संबोधयिष्यति ग्लोबल सिटीजन एकं वैश्विक संघटनमस्ति यत् निर्धनतायाः उन्मूलनाय कार्यं कुर्वन्नस्ति ग्लोबल सिटीजन लाइव चतुर्विंशति होराणां एकः कार्यक्रमः एषः कार्यक्रमः सितंबर मासस्य पञ्चविंशति षड्विंशति तिथौ च भविष्यति यस्य सजीव कार्यक्रमाणां प्रदर्शनं मुंबई न्यूयॉर्क पेरिस रियो डी जेनेरो सिडनी लॉस एंजेलिस लोगास सियोल नगरे च भविष्यति विदेश सचिवः हर्षवर्धन श्रृंगलाः क्वाड शिखर सम्मेलनानन्तरं संवाददाता सम्मेलने उक्तवान् यत् भारत अमेरिकयोः प्रधानमन्त्रिणोः मध्ये अत्युत्साहेन मेलनम् अभूत् तेन कथितं यत् अनयोः देशयोः सम्बन्धान् पञ्च टी इति एतस्य आधारे अवगन्तुं शक्यते पञ्च टी इति एतस्य अर्थः अस्ति ट्रेडिशन ट्रस्टीशिप टैलेंट टेक्नोलॉजी एंड ट्रेड चेति From our perspective, encapsulated our approach to the relationship. I'll try and walk you through some of what was already conveyed by the Prime Minister, who envisioned a decade of transformation, a transformational partnership in the US-India relationship, articulated by what he called, emphasis on tradition, technology, trade, trusteeship, and talent. And I think the five T's, in some senses, summarize our relationship. And I repeat, tradition, technology, trade, trusteeship, and talent. Quad deshanam rashtradhyakshanam sammelane videsh sachivah Harshavardhan Shringalah uktavan yat quad deshanam netarah samakalikasthitinam upari charcham krutavantah api cha covid-19 mahamarim niyantrani kartum mantranam krutavantah तेन इदमपि उक्तं यत् राष्ट्रपतिः बाइडेनः स्पष्टतया उक्तवान् यत् संयुक्त राष्ट्र सुरक्षा परिषदि भारतस्य सदस्यता भवितव्या विदेश सचिवेन कथितं यत् द्वावपि देशौ सहमतिं प्रकटितवन्तौ यत् आतंकवादः एकः महत्वपूर्णः विषयः अस्ति द्वावपि देशौ आतंकवादस्य अपाकरणाय प्रतिबद्धतां प्रकटितवन्तौ तेन इदमपि उक्तं यत् द्वौ अपि देशौ अफगानिस्ताने आतंकवादं विरुध्य युद्धस्य महत्वे चर्चां कृतवन्तौ अफगानक्षेत्रस्य प्रयोगः आतंकी गतिविधीनां कृते न भवेत् इति एतस्य उपरि चर्चा अभूत् संघलोकसेवायोगः विंशतितमवर्षस्य मुख्य लोकसेवापरीक्षायाः परिणामं ख्यापितवान् संघलोकसेवायोगपक्षतः देशस्य अधिकारीवर्गे नियुक्त्यर्थम् आहत्य एकषष्ट्यधिक सप्तशत प्रत्याशिनः सन्ति शुभम कुमारः विंशतिसहस्रविंशत्यां लोकसेवापरीक्षायां सर्वोच्चस्थानं प्राप्तवान् तत्रैव जागृति अवस्थी अंकिता जैन लोकसेवापरीक्षायां क्रमशः द्वितीय तृतीयस्थानं च प्राप्तवत्यौ एतेन परिणाममाध्यमेन भारतीय प्रशासनिकसेवा भारतीय विदेशसेवा भारतीयारक्षिसेवा तथा च केन्द्रीयसेवा असमूहः बसमूहः इति एतेषु नियुक्त्यर्थं संस्तुतमस्ति प्रधानमन्त्रिणः नरेन्द्रमोदिनः वैयक्तिकसम्बन्धः विश्वस्य नेतृभिः सह विशिष्टः भवति प्रधानमन्त्री मोदी यदा राष्ट्रपतिना जो बाइडेनेन सह मिलितवान् तदा सर्वेऽपि विषयाः उभाभ्याम् अत्यन्तसाधारणरीत्या चर्चिताः प्रधानमन्त्रिणः नरेन्द्रमोदिनः विश्वस्य नेतृभिः सह द्विपक्षीयमेलने यत्र एकतः कूटनीतिः सम्मिलिता अस्ति तत्रैव तस्य वैयक्तिकस्तरे व्यवहारः रोचकः अस्ति अमेरिकादेशस्य राष्ट्रपतिना सह तस्य द्विपक्षीयसंवादे यत्र गभीरतया विषयाः चर्चिताः तत्रैव तात्रिकपि क्षणाः सन्ति यदा बाइडेनः तेन सह वैयक्तिकं वृत्तमपि उक्तवान् अस्मिन् संवादे हास्यमपि अभवत् was in Mumbai as vice president, the Indian press asked me, do I have any relatives in India? I'm not sure, but when I was elected as a 29-year-old kid in 1972, before I was sworn in, I got a letter from
a person named Biden, last name, in Mumbai, from Mumbai. Next morning at her press conference going away, and the Indian press said, someone spoke up, you have five Bidens in India. I found out that there was a Captain George Biden who was a captain in the East Indian Tea Company. He apparently stayed and married an Indian woman. जो बाइडेनस्य वृत्तस्य मोदिना स्वीय स्वभावानुगुणं प्रत्युत्तरमपि दत्तम्। आपने भारत में बाइडेन सरनेम के लोगों के सामने कपड़ा डिटेल में जिक्र किया, आपने मेरे साथ भी इस बात का उल्लेख किया था। तो बाद में मैंने काफी कुछ कागजात खोजने की कोशिश की है, कागजात में लेकर के भी आया हूँ, हो सकता है शायद उस पर से कुछ आगे का निकल आए, शायद आपको कुछ काम आए। Some documents. Maybe we'll be able to take this matter forward, and maybe those documents could be of use to you. Are we related? Yes. केंद्रीय सूचना प्रसारण मंत्री अनुराग ठाकुर लेहस्य सिंधु संस्कृति केंद्रे प्रथमस्य हिमालयीय चलचित्र महोत्सवस्य उद्घाटनं कृतवान्। एषः महोत्सवः पञ्चदिनं यावत् चलिष्यति। एषः महोत्सवः आजादी का अमृत महोत्सव इति क्रमे आयोजितं अभवत्। अत्र द्वादश हिमालयी राज्यानां केन्द्रशासित प्रदेशानां चलचित्राणि दर्शयिष्यते। उद्घाटन समारोहे शेरशाह चलचित्रस्य प्रदर्शनं भविष्यति। एतत् चलचित्रं परमवीर चक्रेण सम्मानितस्य कैप्टन विक्रम बत्रा इत्यस्य जीवनाधारितम् अस्ति। अस्मिन् अवसरे अनुराग ठाकुरः उक्तवान् यत् चलचित्र जगत् सर्वाः सांस्कृतिक विविधताः एकमञ्चे स्थापयति। तेन कथितं यत् भारतीय चलचित्र जगता देशस्य प्रतिकोणाय नूतनं अभिज्ञानं दत्तम्। आज पहला हिमालयन फिल्म फेस्टिवल लद्दाख में होने जा रहा है, उसका उद्घाटन करने भी आप सबके बीच में आया। लद्दाख में भविष्य में और फिल्म्स बने, लद्दाख की खूबसूरती को दुनिया भर में दिखाया जाए, लद्दाख के युवाओं को फिल्म डायरेक्शन में, प्रोडक्शन में, क्रिएटिविटी में, कंटेंट क्रिएशन में किसमें अवसर मिले उसमें भी हमारा प्रयास रहेगा। और इंफॉर्मेशन ब्रॉडकास्टिंग मिनिस्टर होने के नाते हमारा प्रयास रहेगा कि शूटिंग्स भी हों, रोजगार स्वरोजगार के अवसर भी मिले, लेकिन साथ ही साथ हमारे यहाँ के कल्चर को भी देश और दुनिया में दिखाने का एक अवसर मिल सके। प्रधानमंत्री सौभाग्य योजनायाः चतुर्वर्षाणि पूसंपूर्णानि। देशस्य प्रत्येकं गृहे प्रकाशः भवेत्, एतदर्थं 17-2000 वर्षे सितंबर मासस्य 25 तिथौ पंडित दीनदयाल उपाध्यायस्य जयन्त्यावसरे सौभाग्य योजना प्रारब्धासीत्। अस्याः योजनायाः अन्तर्गते निर्धन परिवारेभ्यः निःशुल्क विद्युतापूर्तिः प्रदत्ता आसीत्। एतत् वार्ता संस्करणं सम्पद्यते अधुना। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।